विकुण्ठित तदा नो लोपमात्रेण चित्रदोषा जनसते उद्वर्तनमया देवात तथा चन्दनादिभिः उद्वर्तन प्रसादेन नाप्नुयामयमिताम् अग्निवीरे पुरोहिता यज्ञस्य देवमृत्युजा होतारं रत्नधातमा इजतां दत्त्वा वायवस्ता देवावस्मभिता प्रार्पयतो श्रेष्ठातमाय कर्मणे अग्न्याय वेतये मृणानहत्यदातये भरिगन्योता भरिगा सन्नो देवीरवेतया आपा भवन्तु पेतये सन्नो रवे सन्नापो धन्वाना सन्न समनता सन्ना समुद्र आपसमनसनसगत्या द्रुपदाजविममुच्चानस्नाते मलाजविपता पवित्रेण मापो सुन्दन्तो मयिनसा ॐ आत्रयेण रते गङ्गा जमुना च सरस्वती सर्वदे गङ्गके पुण्या श्वेतगङ्गा चतुर्धते भगवते च पाताले स्वर्गे मन्दाकिनी तथा सर्वे समनसा भूत्वा भृङ्गारे द्रापयन्ति ते स्वरस्वावसिन्तन्तो ब्रह्मा विष्णु महेश्वरः वासुदेवो जगन्नाथो तथा शङ्करशरं प्रभो पद्मिनारमारेता भवन्तो वादिना सदा अखण्डलोग्न भगवान् यन्मे नैरतस्तथा वरुणो पावनोऽस्मासा धन्नताना तथा शिवा ब्रह्मणा सहिता शेषो विगताला पन्तुरा सदा कर्ते लक्ष्मी धृते नैधा सोमारे क्षमपानिता बुद्धिर्मा वपो संस्थे तुष्टे कण्ठस्थमातरः एतत्त्वामभिषिञ्चन्तो राहुकेतुश्च ऋषया पतयो देवा देवमातर एव च देवपत्न्या ध्रुवाराजा दैत्यपातो सरोगणा अस्त्राणि सर्वशस्त्राणि राजनो व्यानिनानि च औषधीनं च रत्नानि लालसा वायसास्तते सरिता सागराशीला तीर्थानि जलनादनः देवो नरो गन्धर्वा दध्यो रक्षास एव च एतत्त्वामभिषिञ्चन्तो तत्त्वभूता महेश्वरा कुरुक्षेत्रे जया गङ्गा अक्षयो बलसंज्ञिका गोदावरी तव्यदा गङ्गा नर्मदमलिकर्णिका सवर्णोतानि तीर्थानि भृङ्गारे स्नापयन्तु ते तक्षकादं सते नागा पातालोतलवासिनां सर्वे समनसा भूत्वा भृङ्गारे स्नापयन्तु ते दुर्गे दण्डेश्वरी चण्डी वराही कार्तिके तथा हरसिद्धि तथा काली इन्द्राणी वैष्णवी तथा भद्रकाली विशालाक्षो भैरवा सर्वरूपिणे एते समनता भूत्वा भृङ्गारी स्नापयन्तु ते गोमल्लाभोर्भव स्वाहा श्वेतायां श्वेतकर्माणा श्वेतकर्ताकृतं मधो पञ्चनद्या सरस्वतीमभियन्ता सस्रोजसा पञ्चदा सदसे भवताः। समी च वत्या च बकुले गोदवः तथा अनेन बन्धसायेत मित्राणि विशला तथा।